सरि ग पद नि सा सा नि ध प ग रे सा सरि ग पद नि सा सा नि ध प ग रे सा मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमं सहस्रशीर्षा पुरुषो वेङ्कटेश शिशरोऽवतु वेङ्कटेश शिशरोऽवतु सहस्रशीर्षा पुरुषो वेङ्कटेश शिशरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां कर्मसाफल्यम् सः प्रयच्छ पालयेन्मां कर्मसाफल्यं सः प्रयच्छ य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णं सन्मङ्गलानि भवन्तु सन्मङ्गलानि भवन्तु सन्मङ्गलानि भवन्तु।